ॐ श्री गणेशाय नमः। सिद्धकुञ्जिकास्तोत्र। शिव उवाच। शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम्। येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवानामपि दुर्लभं। गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती। मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिद्ध्येत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ ग्लौं हुं क्लीं जुं सः। ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ज्वल हं सं लं क्षं फट् स्वाहा इति मन्त्रः। नमस्ते रुद्ररूपिणे नमस्ते मधुमर्दिनि नमः केटवहारिणे नमस्ते महिषार्दिनि नमस्ते शुम्भहन्त्रे च निशुम्भासुरजातिनि। जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐङ्कारी सृष्टिरूपाय ह्रीङ्कारी प्रतिपालिका। क्लीङ्कारी कामरूपिणे बीजरूपे नमस्तु ते। चामुण्डा चण्डदाती च येकारी वरदायिनी। विच्चे चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूं दुर्जटेः पत्नी वां वीं बुं वागधीश्वरी। क्रां क्रीं क्रूं कालिका देवी शां शीं शूं मे शुभं कुरु। हुङ्काररूपिणी जं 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 जम्बनादिनी। भ्रां भ्रीं ब्रूं भैरवी भद्रे भवानी ते नमो नमः। अं कं चं टं तं पं यं शं विं दुं ऐं विं हं क्षं। धिजाग्रं धिजाग्रं त्रोट्य त्रोट्य दीप्तं कुरु कुरु स्वाहा। पां पिं पुं पार्वती पूर्णा खां खीं कुं खेचरी तथा। सां सीं सुं सप्तसती देव्या मन्त्रसिद्धि कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागृतिहेतवे। अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तसतीं पठेत् न तस्य जायते सिद्धिररण्ये यथा। इति श्रीरुद्रयामले गौरीतन्त्रे शिवपार्वतीसंवादे कुञ्जिकास्तोत्रं सम्पूर्णम्। ओम श्री दुर्गार्पणमस्तु। हे माँ दुर्गा, मैं इस स्तोत्र पाठ का फल आपको अर्पण करती हूँ। ओम श्री दुर्गाय नमः।